नमो मित्राणि यन्त्रिया ब्लॉगर्स प्रति स्वागतम्। अद्य वयं कुत्र गमिष्यामः इत्युक्ते चेन्नैनगरे प्रचलति अस्ति अस्माकं राज्यसर्वकारस्य प्रदर्शिनी, तत्रैव गमिष्यामः। एषा प्रदर्शिनी कुत्र प्रचलति इत्युक्ते अस्माकं चेन्नै द्वीपाङ्गणे प्रचलति अस्ति। चेन्नै ऐलैंड ग्राउंड्स मध्ये प्रचलति अस्ति एषा प्रदर्शिनी। एषा राज्यसर्वकारीय प्रदर्शिनी बहुशः मकर संक्रमणतः मार्च मासपर्यन्तं भवति। एतस्यां प्रदर्शिन्यां गृहोपयोगीनि वस्तूनि, क्रीडनकानि, वस्त्राणि, कंकणानि, कर्णाभरणानि, ग्रैवेयकानि, बहुविधानि खाद्यानि, बहूनि पानकानि च भवन्ति। एषा प्रदर्शिनी मार्च मासस्य 15 दिनाङ्कं यावत् भविष्यति। इदानीं वयं द्वीपाङ्गणं प्रति गच्छामः वा? मित्राणि, इदानीं वयं प्रदर्शिनी स्थानं प्राप्तवन्तः। मित्राणि, इदानीं वयं कंसाधान्या गमिष्यामः। कंसाधानी इत्युक्ते कप्पन् सासर् इति उच्यते। इदानीं वयं समाप्य अधः गमिष्यामः। कथम् आसीत् वदतु? बहु सम्यक् आसीत्। बहु सम्यक्, उत्तमं, सम्यक् आसीत्। मित्राणि, अग्रिमरीत्या वयम् अत्र गमिष्यामः। पश्यन्तु कथं मम अग्रजः अधः उपविष्टवान् इति। महती शिरोवेदना अस्ति। इतोपि बह्व्यः क्रीडाः सन्ति, परन्तु अहं तत्र न गमिष्यामि। अग्रिममस्ति भोजनम्। मित्राणि, इदानीं वयम् उष्णं सूप् पिबन्तः स्मः। अत्र पश्यन्तु मित्राणि, अस्माकं काफ़ी पेयं वयं स्वीकृत्य प्रदर्शिनीतः प्रस्थानं कृतवन्तः। अन्यैक मिनी ब्लाग् मध्ये मिलामः। राम राम।